श्री गणेशाय नमः। श्री विष्णवे नमः। श्री विष्णोस्तुतिः। कक्षीवानुवाच। वासुदेव नमस्तेस्तु गोविन्द पुरुषोत्तम। दीनवत्सल दीनेश द्वारकेश परेश्वर। ध्रुवे ध्रुवपदं दात्रे प्रह्लादस्यार्तिहारिणे गजस्योद्धारिणे तुभ्यं बलेर्बलिविदे नमः। द्रौपदी चीरसन्तान कारिणे हरये नमः। गराग्निवनवासेभ्यः पाण्डवानां सहायिने यादवत्राणकर्त्रे च सक्रादाभीररक्षिणे गुरुमातृद्विजानां च पुत्रदात्रे नमो नमः। जरासन्धनिरोधार्थ नृपाणां मोक्षकारिणे नृगस्योद्धारिणे साक्षात् सुदाम्नो दैन्यहारिणे वासुदेवाय कृष्णाय नमः सङ्कर्षणाय च प्रद्युम्नायानिरुद्धाय चतुर्व्यूहाय ते नमः। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। कक्षीवानुवाच। वासुदेव नमस्तेस्तु गोविन्द पुरुषोत्तम। दीनवत्सल दीनेश द्वारकेश परेश्वर। ध्रुवे ध्रुवपदं दात्रे प्रह्लादस्यार्तिहारिणे गजस्योद्धारिणे तुभ्यं बलेर्बलिविदे नमः। द्रौपदी चीरसन्तान कारिणे हरये नमः। गराग्निवनवासेभ्यः पाण्डवानां सहायिने यादवत्राणकर्त्रे च सक्रादाभीररक्षिणे गुरुमातृद्विजानां च पुत्रदात्रे नमो नमः। जरासन्धनिरोधार्थ नृपाणां मोक्षकारिणे नृगस्योद्धारिणे साक्षात् सुदाम्नो दैन्यहारिणे वासुदेवाय कृष्णाय नमः सङ्कर्षणाय च प्रद्युम्नायानिरुद्धाय चतुर्व्यूहाय ते नमः। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। कक्षीवानुवाच। वासुदेव नमस्तेस्तु गोविन्द पुरुषोत्तम। दीनवत्सल दीनेश द्वारकेश परेश्वर। ध्रुवे ध्रुवपदं दात्रे प्रह्लादस्यार्तिहारिणे गजस्योद्धारिणे तुभ्यं बलेर्बलिविदे नमः। द्रौपदी चीरसन्तान कारिणे हरये नमः। गराग्निवनवासेभ्यः पाण्डवानां सहायिने यादवत्राणकर्त्रे च सक्रादाभीररक्षिणे गुरुमातृद्विजानां च पुत्रदात्रे नमो नमः। जरासन्धनिरोधार्थ नृपाणां मोक्षकारिणे नृगस्योद्धारिणे साक्षात् सुदाम्नो दैन्यहारिणे वासुदेवाय कृष्णाय नमः सङ्कर्षणाय च। प्रद्युम्नाय निरुद्धाय चतुर्व्यूहाय ते नमः। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। कक्षीवानुवाच वासुदेव नमस्तेऽस्तु गोविन्द पुरुषोत्तम दीनवत्सल दीनेश द्वारकेश परेश्वर। ध्रुवे ध्रुवपदं दात्रे प्रह्लादस्यार्तिहारिणे गजस्योद्धारिणे तुभ्यं बलेर्बलिविदे नमः। द्रौपदी चीरसन्तान कारिणे हरये नमः। गराग्निवनवासेभ्यः पाण्डवानां सहायिने यादवत्राणकर्त्रे च सक्रादाभीररक्षिणे गुरुमातृद्विजानां च पुत्रदात्रे नमो नमः। जरासन्धनिरोधार्थ नृपाणां मोक्षकारिणे नृगस्योद्धारिणे साक्षात् सुदाम्नो दैन्यहारिणे वासुदेवाय कृष्णाय नमः सङ्कर्षणाय च। प्रद्युम्नाय निरुद्धाय चतुर्व्यूहाय ते नमः। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। कक्षीवानुवाच वासुदेव नमस्तेऽस्तु गोविन्द पुरुषोत्तम दीनवत्सल दीनेश द्वारकेश परेश्वर। ध्रुवे ध्रुवपदं दात्रे प्रह्लादस्यार्तिहारिणे गजस्योद्धारिणे तुभ्यं बलेर्बलिविदे नमः। द्रौपदी चीरसन्तान कारिणे हरये नमः। गराग्निवनवासेभ्यः पाण्डवानां सहायिने यादवत्राणकर्त्रे च सक्रादाभीररक्षिणे गुरुमातृद्विजानां च पुत्रदात्रे नमो नमः। जरासन्धनिरोधार्थ नृपाणां मोक्षकारिणे नृगस्योद्धारिणे साक्षात् सुदाम्नो दैन्यहारिणे वासुदेवाय कृष्णाय नमः सङ्कर्षणाय च। प्रद्युम्नाय निरुद्धाय चतुर्व्यूहाय ते नमः। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। कक्षीवानुवाच वासुदेव नमस्तेऽस्तु गोविन्द पुरुषोत्तम दीनवत्सल दीनेश द्वारकेश परेश्वर। ध्रुवे ध्रुवपदं दात्रे प्रह्लादस्यार्तिहारिणे गजस्योद्धारिणे तुभ्यं बलेर्बलिविदे नमः। द्रौपदी चीरसन्तान कारिणे हरये नमः। गराग्निवनवासेभ्यः पाण्डवानां सहायिने यादवत्राणकर्त्रे च सक्रादाभीररक्षिणे गुरुमातृद्विजानां च। पुत्रदात्रे नमो नमः। जरासन्धनिरोधार्थ नृपाणां मोक्षकारिणे नृगस्योद्धारिणे साक्षात् सुदाम्नो दैन्यहारिणे वासुदेवाय कृष्णाय नमः सङ्कर्षणाय च। प्रद्युम्नाय निरुद्धाय चतुर्व्यूहाय ते नमः। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। कक्षीवानुवाच वासुदेव नमस्तेस्तु गोविन्द पुरुषोत्तम दीनवत्सल दीनेश द्वारकेश परेश्वर। ध्रुवे ध्रुवपदं दात्रे प्रह्लादस्यार्तिहारिणे गजस्योद्धारिणे तुभ्यं बलेर्बलिविदे नमः। द्रौपदी चीरसन्तान कारिणे हरये नमः। गराग्निवनवासेभ्यः पाण्डवानां सहायिने यादवत्राणकर्त्रे च सक्रादाभीररक्षिणे गुरुमातृद्विजानां च पुत्रदात्रे नमो नमः। जरासन्धनिरोधार्थ नृपाणां मोक्षकारिणे नृगस्योद्धारिणे साक्षात् सुदाम्नो दैन्यहारिणे वासुदेवाय कृष्णाय नमः सङ्कर्षणाय च। प्रद्युम्नाय निरुद्धाय चतुर्व्यूहाय ते नमः। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। कक्षीवानुवाच वासुदेव नमस्तेस्तु गोविन्द पुरुषोत्तम दीनवत्सल दीनेश द्वारकेश परेश्वर। ध्रुवे ध्रुवपदं दात्रे प्रह्लादस्यार्तिहारिणे गजस्योद्धारिणे तुभ्यं बलेर्बलिविदे नमः। द्रौपदी चीरसन्तान कारिणे हरये नमः। गराग्निवनवासेभ्यः पाण्डवानां सहायिने यादवत्राणकर्त्रे च सक्रादाभीररक्षिणे गुरुमातृद्विजानां च पुत्रदात्रे नमो नमः। जरासन्धनिरोधार्थ नृपाणां मोक्षकारिणे नृगस्योद्धारिणे साक्षात् सुदाम्नो दैन्यहारिणे वासुदेवाय कृष्णाय नमः सङ्कर्षणाय च। प्रद्युम्नाय निरुद्धाय चतुर्व्यूहाय ते नमः। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। कक्षीवानुवाच वासुदेव नमस्तेस्तु गोविन्द पुरुषोत्तम दीनवत्सल दीनेश द्वारकेश परेश्वर। ध्रुवे ध्रुवपदं दात्रे प्रह्लादस्यार्तिहारिणे गजस्योद्धारिणे तुभ्यं बलेर्बलिविदे नमः। द्रौपदी चीरसन्तान कारिणे हरये नमः। गराग्निवनवासेभ्यः पाण्डवानां सहायिने यादवत्राणकर्त्रे च सक्रादाभीररक्षिणे गुरुमातृद्विजानां च पुत्रदात्रे नमो नमः। जरासन्धनिरोधार्थ नृपाणां मोक्षकारिणे नृगस्योद्धारिणे साक्षात् सुदाम्नो दैन्यहारिणे वासुदेवाय कृष्णाय नमः सङ्कर्षणाय च प्रद्युम्नाय निरुद्धाय चतुर्व्यूहाय ते नमः। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। कक्षीवानुवाच वासुदेव नमस्तेस्तु गोविन्द पुरुषोत्तम दीनवत्सल दीनेश द्वारकेश परेश्वर। ध्रुवे ध्रुवपदं दात्रे प्रह्लादस्यार्तिहारिणे गजस्योद्धारिणे तुभ्यं बलेर्बलिविदे नमः। द्रौपदी चीरसन्तान कारिणे हरये नमः। गराग्निवनवासेभ्यः पाण्डवानां सहायिने यादवत्राणकर्त्रे च सक्रादाभीररक्षिणे गुरुमातृद्विजानां च पुत्रदात्रे नमो नमः। जरासन्धनिरोधार्थ नृपाणां मोक्षकारिणे नृगस्योद्धारिणे साक्षात् सुदाम्नो दैन्यहारिणे वासुदेवाय कृष्णाय नमः सङ्कर्षणाय च प्रद्युम्नाय निरुद्धाय चतुर्व्यूहाय ते नमः। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव। कक्षीवानुवाच वासुदेव नमस्तेस्तु गोविन्द पुरुषोत्तम दीनवत्सल दीनेश द्वारकेश परेश्वर। ध्रुवे ध्रुवपदं दात्रे प्रह्लादस्यार्तिहारिणे गजस्योद्धारिणे तुभ्यं बलेर्बलिविदे नमः। द्रौपदी चीरसन्तान कारिणे हरये नमः। गराग्निवनवासेभ्यः पाण्डवानां सहायिने यादवत्राणकर्त्रे च सक्रादाभीररक्षिणे गुरुमातृद्विजानां च पुत्रदात्रे नमो नमः। जरासन्धनिरोधार्थ नृपाणां मोक्षकारिणे नृगस्योद्धारिणे साक्षात् सुदाम्नो दैन्यहारिणे वासुदेवाय कृष्णाय नमः सङ्कर्षणाय च प्रद्युम्नाय निरुद्धाय चतुर्व्यूहाय ते नमः। त्वमेव माता च पिता त्वमेव, त्वमेव बन्धुश्च सखा त्वमेव, त्वमेव विद्या द्रविणं त्वमेव, त्वमेव सर्वं मम देव देव।